Namaskaram, I am Niranjan Matreshwa and I am here to chant Ambrini Suktam. Om Harihi Om Shri Gurubhyo Namaha Harihi Om Atha Ambrini Suktam Om Aham Rudrebhirvasubhischaraamyahamaadityairuta Vishwadevaihi अहं मित्रावरुणो भावी भर्म्यहमिन्द्राग्नि अहमश्विनोभा अहं सोमामाहनसंभिवर्म्यहं त्वष्टारमुतपूषणं भगम् अहं दधामि द्रवीणं हविष्माते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्री संगमानि वसूनां चिकितुषी प्रथमा यज्ञियाणां तां मा देवा व्याददुः पुरुत्रा भूरिस्तात्रां भूर्या वेशयन्तीं मया सो अन्नामत्तियो विपश्याति यः प्राणीति य ईं शृणोत्युक्तम् अमन्तवो मान्त उपक्षियन्ति श्रुतिश्रुतश्रद्धिवन्ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं कामयेतं तामुग्रं कृणोमि तं ब्रह्माणं तमृषिं तं सुमेधाम् अहं रुद्राय धनुरातानोमि ब्रह्मद्विषे हन्तवा ऊ अहं जनाय समदं कृणोम्यहं ध्यावा पृथिवी आविवेशा अहं सोवे पितरामस्य मूर्धन्ममयोनिरप्स्वा अन्तः समुद्रे तथो वितिष्ठे भुवनानु विश्वोतामून्ध्यां वर्ष्मणोपस्पृशामि अहमेव वात इव प्रभां यारभामाणा भुवनानि विश्वा परो दिवापर येन पृथिव्यै तावती महिना सम्बभूव ॐ शान्तिः शान्तिः शान्तिः।